ॐ श्री गणेशाय नमः। अथ श्री मृतसञ्जीवनी स्तोत्रम्। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरम् मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यागुह्यतरं शुभम् महादेवस्य कवचं मृतसञ्जीवनाभिधाम्। समाहितमना भूत्वा शृणुष्व कवचं शुभम्। श्रुत्वैद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेवः प्राच्यां मा पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखां षड्भुजा प्रभुः। सदाशिवो अग्निरूपी ममाग्नेयां पातु सर्वदा। अष्टादशभुजोपेता दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्वा रत्नाकरनिषेवितः। वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राणनायकः सर्वदा गतिः। वायव्यामरुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः। सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्वविद्यानमधिनायकः। ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्मा सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूर्मध्यं सर्वलोकैशस्त्रिनेत्रो लोचनेवतु। भ्रूर्युग्मं गिरीशः पातु कर्णो पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्ति दन्तान्मे गिरिशोर्वतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रथमाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकबन्ध्यः सदाशिवः। गिरीशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। पाङ्गं मे सदा पातु कालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभम्। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तिताम्। सहस्रावर्तनं चास्य पुरश्चरणमीरितम्। यः पठे शृणुयान्नित्यं श्रावेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्स्यशौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तो मशो जयति सर्वदा। अणिमादिर्गुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेत्तेद्य 28 वारकम्।
युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देवा युद्धमध्ये सर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यं यः लोके परत्र च सर्वव्याधि विनिर्मुक्तः सर्वयोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान् तस्माद्दिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरम् मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्यागुह्यतरं शुभम् महादेवस्य कवचं मृतसञ्जीवनाभिधाम् समाहितमना भूत्वा शृणुस्व कवचं शुभम् श्रुत्वैद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिषेवितः मृत्युञ्जयो महादेवः प्राच्यां मा पातु सर्वदा दधानः शक्तिमभयां त्रिमुखं षड्भुजा प्रभुः सदाशिवो अग्निरूपी ममाग्नेयां पातु सर्वदा अष्टादशभुजोपेता दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु पाशाभयभुजः सर्वा रत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यामरुतात्मा मां शङ्करः पातु सर्वदा शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्मा सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भूर्मध्यं सर्वलोकैशस्त्रिनेत्रो लोचनेवतु भ्रूर्युग्मं गिरीशः पातु कर्णो पातु महेश्वरः नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिन्तान् मे गिरिशोर्वतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः कटिद्वयं गिरीशो मे पृष्ठां मे प्रथमाधिपः गुह्यं महेश्वरः पातु ममोरु पातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकबन्ध्यः सदा शिवः गिरीशः पातु मे भार्यां भवः पातु सुतान् मम मृत्युञ्जयो ममायुष्यां चित्तं मे गणनायकः वाङ्गं मे सदा पातु काला सदा शिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभम् मृतसञ्जीवनं नाम्ना महादेवेन कीर्तिताम् सहस्रावर्तनं चास्य पुरश्चरणमीरितम्
यः पठे शृणुयान्नित्यं श्रावयेत् सुसमाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्स्यशौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तो मशो जयति सर्वदा अणिमादिर्गुणैश्वर्यं लभते मानवोत्तमः युद्धारम्भे पठेत्तेद्य अष्टाविंशतिवारकम् युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्ये विसर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यं यः लोके परत्र च सर्वव्याधि विनिर्मुक्तः सर्वयोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान् तस्माद्दिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरम् मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्यतरं शुभम् महादेवस्य कवचं मृतसञ्जीवनाभिधाम् समाहितमना भूत्वा शृणुष्व कवचं शुभम् श्रुत्वैद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिषेवितः मृत्युञ्जयो महादेवः प्राच्यां मा पातु सर्वदा दधानः शक्तिमभयां त्रिमुखां षड्भुजा प्रभुः सदाशिवो अग्निरूपी ममाग्नेयां पातु सर्वदा अष्टादशभुजोपेता दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षो रूपी महेशो मां नैऋत्यां सर्वदावतु पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यामरुतात्मा मां शङ्करः पातु सर्वदा शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्मा सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भूर्मध्यं सर्वलोकैशस्त्रिनेत्रो लोचनेवतु भ्रूर्युग्मं गिरीशः पातु कर्णो पातु महेश्वरः नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिदन्तान् मे गिरिशोर्वतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः कटिद्वयं गिरीशो मे पृष्ठं मे प्रथमाधिपः गुह्यं महेश्वरः पातु ममोरु पातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका
पादौ मे सततं पातु लोकबन्ध्यः सदा शिवः। गिरीशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यां चित्तं मे गणनायकः। पाङ्गं मे सदा पातु कालः सदा शिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभम्। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तिताम्। सहस्रावर्तनं चास्य पुरश्चरणमीरितम्। यः पठे शृणुयान् नित्यं श्रावेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृत्युं सञ्जीवयत्स्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तो मशो जयति सर्वदा। अणिमादिर्गुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेत्वेद्य अष्टाविंशतिवारकम्। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देवा युद्धमध्ये सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यं यः लोके परत्र च। सर्वव्याधि विनिर्मुक्तः सर्वयोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान्। तस्माद्दिदं महागोप्यं कवचं समुदाहृतम्। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरम्। मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यतरं शुभम्। महादेवस्य कवचं मृतसञ्जीवनाभिधाम्। समाहितमना भूत्वा शृणुष्व कवचं शुभम्। श्रुत्वैद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेवः प्राच्यां मा पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखां षड्भुजा प्रभुः। सदाशिवो अग्निरूपी ममाग्नेयां पातु सर्वदा। अष्टादशभुजोपेता दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्वरत्नाकरनिषेवितः। वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राणनायकः सर्वदा गतिः। वायव्यामरुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः। सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्वविद्यानमधिनायकः। ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्मा सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूर्मध्यं सर्वलोकैशस्त्रिनेत्रो लोचनेवतु। भ्रूर्युग्मं गिरीशः पातु कर्णो पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिः दन्तान् मे गिरिशोर्वतु।
मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः कटिद्वयं गिरीशो मे पृष्ठां मे प्रथमाधिपः गुह्यं महेश्वरः पातु ममोरु पातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकबन्ध्यः सदा शिवः गिरीशः पातु मे भार्यां भवः पातु सुतान् मम मृत्युञ्जयो ममायुष्यां चित्तं मे गणनायकः पाङ्गं मे सदा पातु काला सदा शिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभम् मृतसञ्जीवनं नाम्ना महादेवीन कीर्तिताम् सहस्रावर्तनं चास्य पुरश्चरणमीरितम् यः पठे शृणुयान् नित्यं श्रावेत् सुसमाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा स्पृष्ट्वा मृत्युं सञ्जीवयत्स्यशौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तो मशो जयति सर्वदा अणिमादिर्गुणैश्वर्यं लभते मानवोत्तमः युद्धारम्भे पठेत्तेद्य 28वारकम् युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्ये सर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यं यः लोके परत्र च सर्वव्याधि विनिर्मृक्तः सर्वयोगविवर्जितः अजरामरणो भूत्वा सदा 16 वार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान् तस्माद्दिदं महागोप्यं कवचं समुदाहृतम् मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरम् मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्यतरं शुभम् महादेवस्य कवचं मृतसञ्जीवनाभिधाम् समाहितमना भूत्वा शृणुस्व कवचं शुभम् श्रुत्वैद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिषेवितः मृत्युञ्जयो महादेवः प्राच्यां मा पातु सर्वदा दधानः शक्तिमभयां त्रिमुखं षड्भुजा प्रभुः सदाशिवो अग्निरूपी ममाग्नेयां पातु सर्वदा 18 भुजोपेता दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यामरुतात्मा मां शङ्करः पातु सर्वदा शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानमधिनायकः
ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्मा धः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूर्मध्यं सर्वलोकैशस्त्रिनेत्रो लोचनेवतु। भ्रूर्युग्मं गिरीशः पातु कर्णो पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिन्तान् मे गिरिशोर्वतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रथमाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकबन्ध्या सदा शिवः। गिरीशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यां चित्तं मे गणनायकः। वाङ्गं मे सदा पातु काला सदा शिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभम्। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तिताम्। सहस्रावर्तनं चास्य पुरश्चरणमीरितम्। यः पठे शृणुयान् नित्यं श्रावेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्स्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तो मशो जयति सर्वदा। अणिमादिर्गुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेत्वेद्य अष्टाविंशतिवारकम्। युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देवा युद्धमध्ये विसर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यं यः लोके परत्र च। सर्वव्याधि विनिर्मुक्तः सर्वयोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान्। तस्माद्दिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्। एवमाराध्य गौरीशां देवं मृत्युञ्जयेश्वरम्। मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यतरं शुभम्। महादेवस्य कवचं मृतसञ्जीवनाभिधाम्। समाहितमना भूत्वा शृणुष्व कवचं शुभम्। श्रुत्वैद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेवः प्राच्यां मा पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखां षड्भुजा प्रभुः। सदाशिवो अग्निरूपी ममाग्नेयां पातु सर्वदा। अष्टादशभुजोपेता दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु।
पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यामरुतात्मा मां शङ्करः पातु सर्वदा शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्मा सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भूर्मध्यं सर्वलोकैशस्त्रिनेत्रो लोचनेवतु भ्रूर्युग्मं गिरीशः पातु कर्णो पातु महेश्वरः नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिन्तान् मे गिरिशोर्वतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः कटिद्वयं गिरीशो मे पृष्ठं मे प्रथमाधिपः गुह्यं महेश्वरः पातु ममोरु पातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकबन्ध्यः सदा शिवः गिरीशः पातु मे भार्यां भवः पातु सुतान् मम मृत्युञ्जयो ममायुष्यां चित्तं मे गणनायकः पाङ्गं मे सदा पातु काला सदा शिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभम् मृतसञ्जीवनं नाम्ना महादेवेन कीर्तिताम् सहस्रावर्तनं चास्य पुरश्चरणमीरितम् यः पठे शृणुयान्नित्यं श्रावेत् सुसमाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्स्यशौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तो मशो जयति सर्वदा अणिमादिर्गुणैश्वर्यं लभते मानवोत्तमः युद्धारम्भे पठेत्तेद्य अष्टाविंशतिवारकम् युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्ये विसर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यमिह लोके परत्र च सर्वव्याधि विनिर्मुक्तः सर्वयोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान् तस्माद्दिदं महागोप्यं कवचं समुदाहृतम् मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरम् मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्यतरं शुभम् महादेवस्य कवचं मृतसञ्जीवनाभिधाम् समाहितमना भूत्वा शृणुस्व कवचं शुभम् श्रुत्वैद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिषेवितः
मृत्युञ्जयो महादेवः प्राच्यां मा पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखां षड्भुजा प्रभुः सदाशिवो अग्निरूपी ममाग्नेयां पातु सर्वदा। अष्टादशभुजोपेता दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यामरुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्वविद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्मा सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूर्मध्यं सर्वलोकैशस्त्रिनेत्रो लोचनेवतु। भ्रूर्युग्मं गिरीशः पातु कर्णो पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिन्तान् मे गिरिशोर्वतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रथमाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकबन्ध्या सदाशिवः। गिरीशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यां चित्तं मे गणनायकः। वाङ्गं मे सदा पातु काला सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभम्। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तिताम्। सहस्रावर्तनं चास्य पुरश्चरणमीरितम्। यः पठे शृणुयान्नित्यं श्रावेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृत्युं सञ्जीवयत्स्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तो मशो जयति सर्वदा। अणिमादिर्गुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेत्तेद्य अष्टाविंशतिवारकम्। युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देवा युद्धमध्ये विसर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यं यः लोके परत्र च। सर्वव्याधि विनिर्मुक्तः सर्वयोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान्। तस्माद्दिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्।
एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरम् मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनाभिधाम्। समाहितमना भूत्वा शृणुष्व कवचं शुभम् श्रुत्वैद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिषेवितः मृत्युञ्जयो महादेवः प्राच्यां मा पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखां षड्भुजा प्रभुः सदाशिवो अग्निरूपी ममाग्नेयां पातु सर्वदा। अष्टादशभुजोपेता दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यामरुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्वविद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्मा सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूर्मध्यं सर्वलोकैशस्त्रिनेत्रो लोचनेवतु। भ्रूर्युग्मं गिरीशः पातु कर्णो पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिदन्तान् मे गिरिशोर्वतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रथमाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकबन्ध्या सदा शिवः। गिरीशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यां चित्तं मे गणनायकः। वाङ्गं मे सदा पातु काला सदा शिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभम्। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तिताम्। सहस्रावर्तनं चास्य पुरश्चरणमीरितम्। यः पठे शृणुयान्नित्यं श्रावेत् सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्स्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तो मशो जयति सर्वदा। अणिमादिर्गुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेत्वेद्य अष्टाविंशतिवारकम्। युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देवा युद्धमध्ये सर्वदा।
प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यं यः लोके परत्र च सर्वव्याधि विनिर्मुक्तः सर्वयोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान् तस्माद्दिदं महागोप्यं कवचं समुदाहृतम् मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरम् मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्यतरं शुभम् महादेवस्य कवचं मृतसञ्जीवनाभिधाम् समाहितमना भूत्वा शृणुस्व कवचं शुभम् श्रुत्वैद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिषेवितः मृत्युञ्जयो महादेवः प्राच्यां मा पातु सर्वदा दधानः शक्तिमभयां त्रिमुखं षड्भुजा प्रभुः सदाशिवो अग्निरूपी ममाग्नेयां पातु सर्वदा अष्टादशभुजोपेता दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यामरुतात्मा मां शङ्करः पातु सर्वदा शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानमधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्मा सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भूर्मध्यं सर्वलोकैशस्त्रिनेत्रो लोचनेवतु भ्रूर्युग्मं गिरीशः पातु कर्णो पातु महेश्वरः नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिन्तान् मे गिरिशोर्वतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः कटिद्वयं गिरीशो मे पृष्ठां मे प्रथमाधिपः गुह्यं महेश्वरः पातु ममोरु पातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकबन्ध्यः सदा शिवः गिरीशः पातु मे भार्यां भवः पातु सुतान् मम मृत्युञ्जयो ममायुष्यां चित्तं मे गणनायकः पाङ्गं मे सदा पातु काला सदा शिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभम् मृतसञ्जीवनं नाम्ना महादेवेन कीर्तिताम् सहस्रावर्तनं चास्य पुरश्चरणमीरितम् यः पठे शृणुयान्नित्यं श्रावेत् सुसमाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा स्पृष्ट्वा मृत्युं सञ्जीवयत्स्यशौ
आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तो मशो जयति सर्वदा अणिमादिर्गुणैश्वर्यं लभते मानवोत्तमः युद्धारम्भे पठेत्तेद्य 28वारकम् युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्ये विसर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यमिह लोके परत्र च सर्वव्याधि विनिर्मुक्तः सर्वयोगविवर्जितः अजरामरणो भूत्वा सदा 16 वार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान् तस्माद्दिदं महागोप्यं कवचं समुदाहृतम् मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्।